कामेषु विविल्सायां च मानवाः हेतुनैव समीहन्ते आयुषो यशसश्रिया त्वं कल्पकविर्दक्षसु भगोऽमृतभाषण न कर्ता नेहसे किञ्चित् जडोन्मत्तपिशाचवल् जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसे अग्निना मुक्तो गङ्गाम्भस्थैव द्विप त्वं हि न पृच्छतां ब्रह्मण्यात्मज्ञानन्दकारणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मना श्रीभगवानुवाच इदनैवं महाभागो ब्रह्मण्येन सुमेधसा पृष्ठस्थभाजितप्राः प्रश्रयावनतन्तुजा ब्राह्मण उवाच सन्ति मे गुरवो राजन् बहवो बुद्धिपाश्रिता यतो बुद्धिमुपादाय मुक्तोडामि हतान् शृणु पृथिवी वायुराकाशमापो अग्निश्चन्द्रमा रविः कपोतो अजगरः सिन्धुः पतङ्गो मधुरगजः मधुहा हरिणो मीन पिङ्गला गुरुरोर्भग कुमारी शरगर सर्पौर्णनाभिः सुपेशकृल् एते मे गुरवो राजंस्तदुर्विंशतिराश्रिताः शिक्षावृत्तिभिरेतेषाम् अन्वशिक्षमिह आत्मनः यतो यदनुशिक्षामि यथा वा नाहुषात्मज्या तत्तथा पुरुषव्याघ्र निबोध कथयामि ते भूतैराक्रम्यमाणोऽपि धीरो दैववशानुगैः तद्विद्वान् न चलेन्मार्गात् अन्वशिक्षं क्षितेरव्रतम् शस्यपरार्थ सर्वेह परार्थैकान्तसम्भव साधु शिक्षेत भूभृतो न कशिष्य परात्मताम् प्राणवृत्तीव सन्तुष्येन्मुनिर्नैव इन्द्रियप्रियैः ज्ञानं यथा न नश्येत नावकीर्येत वाङ्मनः विषयेष्वाविशन्योगी नानाधर्मेषु सर्वदा गुणदोषव्यभेदात्मा न विषज्येत वायुवद् पार्थिवेषु हदेहेषु प्रविष्टस्तद्गुणाश्रय गुणयर्न युज्यते योगी गन्धैर्वायुरिव आत्मदृक् अन्तर्हितस्य स्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्याप्त्या व्यवच्छेदमसङ्गमात्मनो मुनिर्नभस्त्वं विदतस्य भावेत् तेजोपन्नमयैर्भावैर्मेघाद्यैर्वायुनैर्दैः न स्पृश्यते नभस्तद्वत्कालसृष्टैर्गुणैः पुमान् स्वच्छप्रकृतितस्निग्धो माधुर्यस्तीर्थभूनृणां मुनिपुनात्यपान्मित्रमीक्षोपस्पर्शकीर्तनैः तेजस्वी तपसा दीप्तो दुर्धर्षोदरभाजना सर्वभक्षोऽपि युक्तात्मा नादत्ते मनमग्निवत् क्वचिच्छन्न क्वचित् स्पष्ट उपास्यश्रयै इच्छतां भुङ्क्ते सर्वत्र दातॄणां दहन् प्रागुत्तराशुभम् सुमाय्या सृष्टमिदं सदसल्लक्षणं विभु प्रविष्ट ईयते तत्तत्स्वरूपोऽग्निरिव इधसि विसर्गात्या श्मशानान्ताभावादेहस्य नात्मना कलानामिव चन्द्रस्य कालेन व्यक्तवर्त्मना कालेन ह्योघवेगेन भूतानां प्रभवाप्ययो नित्यापपित दृश्येते आत्मनोऽग्नेर्यथार्चिषाम् गुणैर्गुणानुपादत्ते यथा कालं विमुञ्चति न तेषु युज्यते योगी गोभिर्गा इव गोपति उद्यते स्वेन भेदेन व्यक्तिस्थ इव तद्गदा लक्ष्यते स्थूलमतिभिरात्मा चावस्थितोऽर्कवत् नातिस्नेहप्रसङ्गो वा कर्तव्यक्वापि केनचित् कुर्वन् विन्देत सन्तापं कपोद इव दीनधीः कपोदः कश्चनारण्ये गतनीडो वनस्पतो कपोत्या भार्यया सार्धमुवासा कदचित् समाः कपोतौ स्नेहगुणितहृदयो गृहधर्मिणौ दृष्टिं दृष्ट्या अङ्गमङ्गेन बुद्धिं बुद्ध्या बबन्धतो शय्यासनाटनस्थानवार्ता क्रीडासनादिकं विधिनीभूय विस्रब्धौ चेतुर्वनराजिषु यं यं वाञ्छति साराधिं तर्पयन्त्यनुकम्पिता तं तं समनयत् कामं कृच्छ्रयणाप्यजितेन्द्रिया कपोदी प्रथमं गर्भं गृह्णति काल आगते अण्डानि सुषुवे नीडे सुपत्युः सन्निधौ सति तेषु काले विजायन्तार्जितावयवाहरे शक्तिभिर्दुर्विभाव्याभिः कोमलाङ्गतनूरुहा प्रजा पुरुषतु प्रीतौ दम्पती पुत्रवत्सलौ शृण्वन्तौ कूजितं तासां निर्वृतौ